తవమానస్సు వర్ధన పవిత్రే నిచరిషణి యోపాస పునాతు మా పునంతు మా దేవజనా పునంతు మనబోధియా పునంతు విశ్వ ఆజవ జాతవేద పవిత్రవతు పవిత్రేణ పునాహి మా శుక్రేణ దేవదీర్యతు అగ్నే క్రత్పాక్రతు గుమ్రను యత్తే పవిత్రమర్చిషి అగ్నే విదతమంతరా బ్రహ్మతేన పునీమహే ఉభాభ్యాం దేవ సవిత పవిత్రేణ సవేన చ ఇదం బ్రహ్మ పునీమహే వైష్దేవీ పునతీ దేవ్యాగాతు యస్యై భక్తి స్తనువో వీత పృష్ఠాః తజామదంతస్తథమాద్యేషు వజగ్గుస్యామపతజోరజీణాం వైష్పానరో రశ్మభిర్మాపునాతు వాతః ప్రాణేనే శిరోమజో భూః జావా పృథివీ పజసాపజోభిః ఋతావరీ యజ్ఞియే మాపునీతాం బృహద్భిః సవితస్తృభిః వరిషిష్ఠైర్తే వమన్మభిః అగ్నే దక్షైః పునాహి మా యేన దేవా అపునత యేనాపో దివ్యంకషః తేన దివ్యేన బ్రహ్మణా ఇదం బ్రహ్మ పునీమహే యః పాపవాణీ రధ్యేతి ఋషిభిః సంభృతగుం రసం సర్వగుం సపూతమశ్నాతి స్వదిదం మాతరిష్మనా పావమానీర్యో అధ్యేతి ఋషిభిః సంభృతగుం రసం తస్మై సరస్వతీ దుహే క్షీరగుం సర్పిర్మధూదకం పావమానీ స్వస్య జనీః సుదుఖా హి పయస్పతీః ఋషిభిః సంభృతో రసః బ్రాహ్మణేష్వమృతగం హితం పాపవాణీర్దిశంతు నః ఇమం లోకమథో అముం కామాన్ సమర్థయంతు నః దేవీర్దేవైః సమాభృతాః పాపవాణీ స్వస్య జనీః సుదుఖా హి కృతశ్చ్యుతః ఋషిభిః సంభృతో రసః బ్రాహ్మణేష్వమృతగం హితం యేన దేవాః పవిత్రేణ ఆత్మానం పునతే సదా తేన సహస్రధారేణ పావమాన్యః పునంతు మా ప్రాజాపత్యం పవిత్రం శతోద్యామగుం హిరణ్మయం తేన బ్రహ్మవిదో భయం పూతం బ్రహ్మ పునీమహే ఇంద్రస్సునీతి సహ మా పునాతు సోమస్వస్యావరుణ సమీచ్యా యమో రాజా ప్రభృణాభిః పునాతు మా జాతవేదామోర్జయం చాపునాతు భూర్భువస్సువః తచ్చంజోరావృణీమహే గాతుం యజ్ఞాయ గాతుం యజ్ఞపతయే దైవీ స్వస్తిరస్తు నః స్వస్తిర్మానుషేభ్యః ఊర్ధ్వం జిగాతు భేషజం శన్నో అస్తు ద్విపదే శంచతుష్పదే ఓం శాంతిశ్శాంతిశ్శాంతిః వాస్తోష్పతే ప్రతిజానీః యస్మాన్ స్వావేశో అనమీవో భవానః యత్తే మహే ప్రతి తన్నో జుషస్పశన్న ఏషి ద్విపదే శంచతుష్పదే వాస్తోష్పతే షగ్మజా సగుం సదా తే సక్షీమహిరణ్వయా గాతుమత్యా ఆవహ క్షేమ ఉదయోగే వరన్నో యూజం పాత స్వస్తిభిః సదా నః అమీవహావాస్తోష్పతే విశ్వారూపాంజా విశన్ సఖా సుషేవ ఏధినః శివగుం శివం. ఓం ప్రసుక్మంతాధియసానస్య సక్షణివరేభిర్వరాగుం అభిషుప్రసీదత అస్మాకమింద్ర ఉభయం జుజోషతి యత్ సౌమ్యస్యాంధసోపుబోధతి అనృక్షరా ఋజవః సంతు పంథాయేభిః సఖా యోజంతి నో వరేయం సమర్యమాసం భగో నో నినీయాత్ సంజా ఆస్పత్యగుం సుజమమస్తు దేవాః అభ్రాతృఘ్నీం వరుణాపతిఘ్నీం బృహస్పతే ఇంద్రాపుత్రఘ్నీం లక్ష్మ్యంతామస్యై సవితః సువ అఘోరచక్షురపతిఘ్నేధి శివాపతిభ్యః సువనా సువర్చాః జీవసూర్దేవ కామాస్యో నాశన్నో భవద్విపదేశం చతుష్పదే ఇదమహయాత్పయి పతిఘ్నలక్ష్మిస్తాన్ నిర్దిశామి జీవాగుం రుదంతి విభజంతే అధ్వరే దీర్ఘామనుప్రసితిం దీధియుర్నరః వామం పితృభ్యోజ ఇదగుం సమేరిరే వజఃపతిభ్యో జనయః పరిష్పజే వ్యుక్షక్రూరముదచన్పాప ఆస్యై బ్రాహ్మణాస్నపనగుం హరంతు అవీరగ్నీరుదచన్పాపః అరియంతో అగ్నిం పరియంతు క్షిప్రం ప్రతీక్షంతాగుష్పశ్రువో దేవరాశ్చ ఖేన సః ఖేరథః ఖేయుగస్య శచీపతే అపాలామింద్రత్రిః పూర్త్యకరత్ సూర్యవర్చసం శంతే హిరణ్యగుం శము సంతాపశ్యంతే మేథీ భవతు సంయుగస్య తృత్మా శంత ఆపశ్యత పవిత్రా భవన్పథాపత్యా తన్వగుం సగుం సృజస్వా హిరణ్యవర్ణాశ్రుతజః పావకాః ప్రచక్రమురుహి పావద్యమాపః శతం పవిత్రా వితతాః యాసుతాభిష్ట్వా దేవః సవితా పునాతు హిరణ్యవర్ణాశ్రుతజః పావకా యాసు జాతః కశ్యపో జాస్వగ్నిః
या अग्निंगद्धन्दधिरे सुपर्णास्तास्ता पश्यग्नस्यो नाम्भवन्तु या सागुम् राजा वरुणो याति मध्ये सत्यानृते अवपश्यञ्जनानाम् या अग्निंगद्धन्दधिरे सुवर्णास्तास्ता पश्यग्नस्यो नाम्भवन्तु या सा अन्देवादिविकृण्वन्ति भक्षै या अन्तरिक्षे बहुधा निविष्टाः या अग्निंगद्धन्दधिरे सुवर्णास्तास्ता पश्यग्नस्यो नाम्भवन्तु शिवेन त्वाचक्षुषा पश्यन्तापश्शिवया तन्तोपस्पृशन्तुत्पचन्ते घृतश्च्युतश्च योजाः पावकास्तास्ता पश्यग्नस्यो ना भवन्तु परित्वा गिर्वणो गिर इमा भवन्तु विश्पतः वृद्धा युवद्वृद्धयो जुष्टा भवन्तु जुष्टयः आशासानेत्येषा पूषात्तेतो नयतु हस्तगृह्याश्विनौ ऊत्पा प्रवहतागुं रथेन गृहान् गच्छ गृहपत्नी यथा सोवशिनी त्वं विदथ मावदासी सोमः प्रथमो विविदे गन्धर्वो विविद उत्तरः तृतीयो अग्निष्टे पतिस्तुरीयस्ते मनुष्यजाः सोमो ददद्गन्धर्वाय गन्धर्वो ददद्ग्नये रयिञ्च पुत्रागुश्चादादग्निर्मह्यमथो इमाम् गृह्णामि ते सुप्रजास्ताय हस्तं मया पत्या जरदष्टिर्यथा सह भगो अर्यमास पिता पुरन्धिर्मह्यन्ता दुर्गारुहवत्याय देवाः तेह पूर्वे जनासो यत्र पूर्ववहो हिताः मूर्धन्वानु यत्र सौभ्रवः पूर्वो देवेभ्य आतपतु सरस्वतिप्रेदमवसुभगे वाजिनीवति तान् पाविश्वस्य भूतस्य प्रगायामस्य ग्रतः य एति प्रदिशः सर्वादिशोऽनुपवमानः हिरण्यहस्त ऐरम्मः सत्पावन्मन संकृणोतु एकविषे विष्णुस्त्वान्ते दुर्वे ऊर्जे त्रीणि व्रताय चत्वारि मायो भवाय पञ्च पशुभ्यः षडृतुभ्यः सप्त सप्तभ्यो होत्रा आभ्यो विष्णुस्त्वान्वेतु सखा सप्तपदा भव सखायौ सप्तपदा बभूव सख्यन्ते गमे जगुं सख्यात्ते मायोषगुं सख्यान्मे मायोष्ठाः समयावसङ्कल्पावहै सम्प्रजौ रोचिष्णु सुवनस्य मानौ इषमूर्जमभिसंवसानौ सन्नौ मनागुंसि संव्रता समुचित्तान्याकरम् सात्वमस्य मोहममोहमस्मि सात्पञ्जौरहं पृथिवी त्वगं रेतोऽहगं रेतो भृत्वं मनोऽहमस्मि वाक्त्वगं सा वाहमस्म्यत्वगं सा मामनुव्रता भव पुगुंसे पुत्राय देत्तवै श्रियै पुत्राय देत्तव एहि सूनृते सोमाय जनिविदे स्वाहा गन्धर्वाय जनिविदे स्वाहाग्नये जनिविदे स्वाहा कन्यला पितृभ्यो यतीपतिलोकमवदीक्षामदास्थस्वाहा प्रेतो मुञ्चाति नामुतः सुबद्धा ममुतस्करतु यथेयमिन्द्रमेढ्वस्सु पुत्रा सुभगा सती इवान् त्वमिन्द्रमेढ्वस्सु पुत्रागुं सुभगां कृणु दशा आस्यां पुत्रा नाथेः पतिमेकादशं कृधि अग्निरैतु प्रथमो देवता नागुंसोऽस्यै प्रजां मुञ्चतु मृत्युपाशात् तदयगुं राजा वरुणोऽनुमन्यतां यथेयग्गुस्त्री पौत्रमघन्नरोदात् इमामग्निस्त्रायताङ्गारुहपत्यः प्रजामस्यै नयतु दीर्घमायुः अशून्योपस्था जीवतामस्तु माता पौत्रमानन्दमभिप्रबुध्यतामियम् माते गृहे निशिघोष उत्थादन्यत्र त्वद्रुदत्यः संविशन्तु मा त्वम्बिकेश्युर आपधिष्ठा जीवपत्नीपतिलोके विराज पश्यन्ति प्रजागुं सुमनस्यमानाम् यौस्ते पृष्ठगुं रक्षतु वायुरुरु अश्विनौ च स्तनन्धजन्तकुं सविताभिरक्षतु आवाससः परिधानात् बृहस्पतिर्विश्वे देवा अभिरक्षन्तु पश्चात् अप्रजस्तां पौत्र मृत्युं पाप्मानमुत बाघम् शीर्ष्णस्रजमिवोन्मुच्य द्विषद्भ्यः प्रतिमुञ्चामि पाशम् इमं मे वरुण तत्पायामित्पन्नो अग्ने सत्पन्नो अग्ने त्वमग्ने अयास्यया सन्मनसाहितः अयासनु हव्यमुहिषे यानो धेहि भेषजम् आतिष्ठे ममस्मा नमस्मे वत्तग्स्थिरा भव अभितिष्ठवृतन्यतः सहस्रवृतनायतः इयन्नार्युपब्रूते कुल्पान्यापपन्तिका दीर्घायुरस्तु मे पतिर्जीवातु शरदशतम् तुभ्यमग्रे पर्यवहन् सूर्यां वहतु नासः पुनः पतिभ्यो जायान्दा अग्ने प्रजया सह पुनः पत्नीमग्निरदादायुषा सह वर्चसा
दीर्घाजुरस्याजः पतिः स एतु शरदशतम् विश्वा उतत्पजा वयन्धारा उदन्या इव अतिगाहे महिद्विषः आतिष्ठे मम स्मानम् अर्यमदन्दु देवम् कन्या अग्निमयक्षता स इमान् देवो अध्वरः प्रेतो मुञ्चापि नामुतः सुबद्धा ममुतस्करतु तुभ्यमग्रे पर्यवहन् पुनः पत्नीमग्निरदाद्विश्वा उतत्पया वयमातिष्ठे मम स्मानम् त्वमर्यमा भवसि यत्कनीनान्नामस्पथावत्स्पर्यम् बिभर्षि अञ्जन्ति वृक्षगुम् सुधितन्नकोभिर्यद्दम्पती समनसा कृणोषि तुभ्यमग्रे पर्यवहन् पुनः पत्नीमग्निरदाद्विश्वा उतत्पया वयमातिष्ठे मम स्मानम् प्रत्वा मुञ्चामि वरुणस्य पाशाद्येन त्वा बध्नात् सपिता सुकेतः धातुश्च योनौ सुकृतस्य लोकेऽस्योऽनन्ते सह पत्या करोमि इमम् विश्यामि वरुणस्य पाशयमबध्नीत सपिता सुषेवः धातुश्च योनौ सुकृतस्य लोकेरिष्टान् त्वा सह पत्या कृणोमि अयाश्चाग्नेऽस्य नभिषस्तीश्च सत्यमि त्वमया असि अयसा मनसा धृतो यसा हव्यमूहिषे यानो धेहि भेषजम् सत्येनोत्तभिता भूमिः सूर्येणोत्तभिताद्यौः ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अभिश्रितः युञ्जन्ति प्रध्नै योगे योगे सुकिगुं सुकगुं शल्मलिं विश्वरूपगुं हिरण्यवर्णगुं सुवृतगुं सुचक्रम् आरोहवद्भमृतस्य लोकगुस्योनं पत्ये वहतुं कृणुष्पा उदुत्तरमारोहन्ती व्यस्यन्ती पृतन्यतः मूर्धानं पत्युरारोह प्रजया च विराट् भव सम्राज्ञीष्पशुरे भव सम्राज्ञीष्पश्रुवां भव नदान्दरि सम्राज्ञी भव सम्राज्ञी अधिदेवृषु स्नुषाणागुष्पशुराणां प्रजायाश्च धनस्य च पतीनां च देवृणां च सजातानां विराट् भव नीललोहिते भवतः कृत्यासक्तिर्व्यज्यते एधन्ते स्याज्ञातजः पतिर्बन्धेषु बध्यते ये बद्धश्चन्द्रम् वहतु यक्ष्मायन्ति जनागुम् अनु पुनस्तानु यज्ञया देवानयन्तु यत आगताः मा विदन्परिपन्थिनो य आसीदन्ति दम्पती सुगेभिर्दुर्गमतीतामपद्रान् परातजः सुगम् पन्थानमारुक्षमरिष्टग्रस्पस्ति वाहनम् यस्मिनु वीरो नरिष्यत्यन्येषाम् विन्दते वसु तामन्दसाना मनुषो दुरोण आधत्तगुम् रजिन्दशवीरम् वचस्य वे कृतम् तीर्थगुम् सुप्रपानगुम् शुभस्पतीस्थाणुम् पथेष्ठामपधुर्मतिगुम् हतम् अजन्नो मह्याः पारग्नस्वस्तिने षड्वनस्पतिः सीरानः सुतरा भवदीर्घायुत्पाय वर्चसे अस्य पारे निरुतस्य जीवा ज्योतिरशीमहि मह्या इन्द्रस्वस्तये यदृते चिदभिश्रिषः पुरा जर्तृभ्य आतृदः सन्धाता सन्धिम् मघवा पुरोपसुर्निष्कर्ता विहृतम् पुरः इडाभग्न इमम् मे वरुण तत्पायामित्पन्नो अग्ने सत्पन्नो अग्ने त्वमग्ने अजासि ये गन्धर्वा अप्सरसश्च देवीरेषु वृक्षेषु वानस्पत्येष्पासते शिवास्ते अस्यैवद्भै भवन्तु माहिगुंसिषुर्वहतु मुह्यमानाम् या ओषधयो या नद्यो या निधन्वानि ये वदा ते त्वावधुप्रजापतीम् प्रत्ये मुञ्चन्त्वगुम्हसः सङ्काशयामि वहतुम् ब्रह्मणा गृहैरघोरेण चक्षुषा मैत्रेण पर्याणद्धम् विश्वरूपम् यदस्यागुस्योनम् पतिभ्यः सपिता कृणोतु ततु आवामगन् सुमतिर्वाजिनी वसून्यश्विना हृत्सुकामागुम् अयगुम् सता अभूतम् गोपामिथुना शुभस्पती प्रिया अर्यम् नो दुर्यागुम् अशीमहि अयन्नो देवस्य पिता बृहस्पतिरिन्द्राग्निमित्रावरुणा स्वस्तये स्पष्टा विष्णुः प्रजया सकम् रराणः काम आयातम् कामायत्पा विमुञ्चतु शर्मवर्मेदमाहरास्यैनार्या उपस्थिरे सिनीवारि प्रजायतामियम् भगस्य सुमता असत् गृहान् भद्रान् सुमनसः प्रपद्ये वीरग्निवीरवतः सुवीरादु इराम् वहतो कृतमुक्षमाणास्तेष्पहगुम् सुमनाः संविशामि आगन्गोष्ठम् महिषी गोभिरश्वैराजुष्मत्पत्नी प्रजया आस्पर्वितु बह्वीम् प्रजाञ्जनयन्ती सुरत्ने ममग्निगुम् शतहिमाः सपर्यातु अजमग्निर्गृहपतिः सुसगुम् सत्पुष्टिवर्धनः
yatha bhagasya abhyam dadat rajim pushtimatho prajam prajaya abhyam prajapata indra agni sharma yachatam yathaina yor na pramiyata ubhayor jivato prajah tena bhutena havishajam apyayatam punah jajai yamasma ava akshusta gumrasena abhidaddhatam abhidaddhatam payasabhirashtrena vardhatam kaya sahasra poshase maustamana pekshitau ihai vastam maviyoshtam vishpamajur vyashnyutam mahya indraspastaje dhrupaithi poshyamaya mahyam padat bruhaspadih maya patya prajavati sanjeva sharadashyatam pashta jayama janayat pashta asyaitvam patim pashta sahasra majugum shidirtha majih krunotuvam imam me varuna tatpaya mitpanno agne satpanno agne tamagne ajasi iha gavah prajayattha mihashpa iha purushah iho sahasra dakshino rajasposho nishidatu somena ditya balina somena prithivi drutha atho nakshatra namesha mupasthe soma adhitah praspastha prejam prajaya bhuvanesho cheshta iha priyam prajaja te samurdhyata vasmin grihe garha patyaya jagrihi ena patya tanvagam sakam srujaspatha jibri vidatha mavadasi sumangali riyam vadhuri magum sameta pashyata saubha agyamasyai dattvaya thastam viparetana dhruvakshidir dhruvajo nirdhruvamasi dhruvatasthitam tvannakshatranam vedhyasi samapahi pratanyatah सप्तर्षजः प्रथमां कृत्तिका नामरुन्धतीं यद्ध्रुपतागुम्हनिल्युः षट्कृत्तिका मुख्ययोगं वहन्तीयमस्माकमेधत्पष्टमी सदसस्पतिमद्भुतं प्रियमिन्द्रस्य काम्यं सलिं मेधामयाशिषम् उद्दीप्यस्पजातवेदोपघ्नन्निरृतिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा मानो हि गुंसीज्जातवेदो गामश्वं पुरुषं जगतु अभिभ्रतग्न आगहि श्रियामा परिपातया उदीर्ष्पातो विश्वापसो नमसेडामहेत्पा अन्यामिच्छत्रफर्यगुं सञ्जायां पत्या सृजा उदीर्ष्पातः पतिपतिः केशा विश्वापसुं नमसा गीर्भिरीट्टे अन्यामिच्छपितृषदं व्यक्ता गुंसते भागो जनुषा तस्य विद्धि अग्ने प्रायश्चित्ते त्वन्देवानां प्रायश्चित्तिरसि ब्राह्मणस्तानाथकामः प्रपञ्चे यास्यां पतिघ्नीरनु प्रजाघ्नी पशुघ्नी लक्ष्मिघ्नी चारघ्नीमस्यैतां गृहोलिस्काः वायो प्रायश्चित्त आदित्यप्रायश्चित्ते प्रजापते प्रायश्चित्ते त्वन्देवानां प्रायश्चित्तिरसि ब्राह्मणस्तानाथकामः प्रपद्ये यास्यां पतिघ्नी तनुः प्रजाघ्नी पशुघ्नी लक्ष्मिघ्नी चारघ्नीमस्यैतां कृणोमि स्वाहा प्रसवश्चोपयामश्चकातश्चार्णवश्च धनुषिश्च द्रविणं च भगश्चान्तरिक्षं च सिन्धुश्च समुद्रश्च सरस्पागुश्च विश्वं यचाश्च तेजं विष्मो यश्च नोद्वेष्टितमेषां जम्भे दध्म स्वाहा मधुश्च माधवश्च शुक्रश्च शुचिश्च नभश्च नभस्यश्चेषश्चोर्जश्च सहश्च सहस्यश्च तपश्च तपस्यश्च तेयम् विष्मो यश्च नोद्वेष्टितमेषां जम्भे दध्म स्वाहा चित्तं च चित्तिश्चाकूतं चाकूतिश्चाधीतं चाधीतिश्च विज्ञातं च विज्ञानं च नाम चक्रतुश्च दर्शश्च पूर्णमासश्च तेयम् विष्मो यश्च नोद्वेष्टितमेषां जम्भे दध्म स्वाहा भूस्पाहा भुवस्पाहा सुभस्पाहो गुस्पाहा अपश्यन्ता मनसा चेकितानं तपसो जातं तपसो विभूतम् इह प्रजामिह रजिगुम्ररानः प्रजाजस्पप्रजया पुत्रकामा अपश्यन्ता मनसा दीर्घ्याना गुस्पाया अन्तनुरुत्वियेनाथमानाम् उपमा मुच्चाजुपतिर्बभूजाः प्रजाजस्पप्रजया पुत्रकामे समञ्जन्तु विश्वे देवाः समापो हृदयानिनौ संवातरिष्पा सन्धाता समुदेष्ट्रीदिदेष्टुनौ प्रजापते तन्वं मेजुषस्पत्पष्टर्देवेभिः सहसाम इन्द्रा विश्वैर्देवैरातिभिः
Sakundarana Pukumsam Bahunam Matarasyama Anah Prajanjanayatu Prajapati Raja Rasaja Sabanak Paryama Adur Mangali Patiloka Mati Shashanno Bhavad Vipade Shanchatushpade Tampu Shanchipata Mamera Yaspajasyam Bijam Manushya Vapanti Yana Uru Ushati Visraya Payasya Mushantah Prahare Vashepham Arohoru Mupabaru Haspabahum Parishpadas Pajajagum Subanasya Banaha Tasyam Pushyatam Vithano Sayoni Bhaktim Prajan Janayam Tausare Tasa Ardrajaran Yayatraman That Purusham Purushena Shakraha Tadetau Vithano Sayoni Prajajamrute Neha Gatchatam Ahangardha Badatha Boshathishpaham Vishpeshupuvaneshpantaha Aham praja ajanayam pitruna mahanjanibhyo avarishu putranu Putrine bakumarina vishpamajur vyashnutam Ubhahiranya peshasabitiho otrakrutatvasu Dashasyanta brutayakakum shamuthoro mashakum hatho deveshu kurudutodubaha Vishnur yonin kalpayatut pashtarupani pikum shatu Asinchatut prajapatirthata garthandadhatu te Garbhante hi Sinivadi, Garbhante hi Saraspati, Garbhante Ashvinau Deva Vadhattam Pushkarasraja, Hiranyaji Araniyan Nirmanthato Ashvina, Tante Garbhagum Havamahe Dasame Masi Sutate, Yatheyam Prithivi Mahi Tishthanti Garbhamadathe, Evan Pangarbhamadhats Padasame Masi Sutate, Yatha Prithim Yagni Garbhad Yaur Yathendrena Garbhini, Vajur yatha dishaṁ gadbha evaṁ gadbhaṁ dadhāmite Vishno shreshthe narupena syaṁ nāryāṁ gavīnyāṁ Kumāgum saṁ gadbha vādhehi dashame vāsi sūtave Nejamesha parāpatasa putrah punarāpata Asyaime putraka māyai gadbha vādhehi yah kumānu Viyasya yonim pratireto gruhāna pumāṁ putrodhi yatāṁ gadbho antaha Tam mata dashamasa vibhartu sajayatam viratamasvanam Ate gadbho yonimetu puman vada iveshuthim Aviro jayatam putraste dashamasya Karomite prajapatya magadbho yonimetu te Anunah purno jayatam ashlono pishachadhitah Pumaguste putro naritam pumananu jayatam Tani bhatrani bijaan girushabhajanayantunau Yani bhatrani bijaan girushabhajanayantinaha Taistvam putranu vindasvasa prasurdhenukabhava Kamas samurdhyatam mahyamaparajitameva me Yankamam kamaye devatam me vayo samardhaya Aduhavam parihavam parivadam parikshapam Duspapnam duruditam tadvishathyo dishamyaham Anuhutam parihutakum shakuner yadashakunam Mrugasya srutamakshnaya tadvishathyo dishamyaham Aratte agnirasparat parashurastute Nivate tvamhivarshatu spastite Stuvanaspate spastime stuvanaspate Namashyakurtsade rudraya namo rudraya shakurtsade Goshthamasi namaste astu mamahi gumsi Sikasi nasi vajro namaste astu mamahi gumsi Udgate vashakune samagayasi Brahma putra ivasavane shushakumsasi Svastinashakune astu pratinasumana bhava Prataraknim pratarindragum havamahe Pratar mitra varuna pratarashvina Pratar magam pushanam brahmanaspatim Pratas soma mutarudragum huveva Pratarjitam bhagamugragum huveva vayam putramadidher yovidharta Adhraschityam manyamanasturaschitraja chityam bhagam bhakshityaha Bhagapranetar bhagasatyaradho bhagevandhiyamudavadadannaha Bhagaprano janayago bhirashpair bhagapranrubhyam rubantasyama Utedanim bhagavantasyamota prabhitva utamadhye anham Utoditamaghavan suryasya vayan devanagum sumatau syama Bhaga eva bhagavagum astu devastena vayam bhagavantasyama Tanta bhagasarvaijyo havimisano bhagapura eva bhaveha Samadbharayoshaso namantatadhikrave vashuchaje padaya Arvachinam vasuvidam bhagannorathamivashpavajina avahantu
अश्पावतीर् गोमतीर्न उषासो वीरपतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीना यूयं पात स्वस्तिभिः सदा नः इमाङ्खनां योषधीं वीरुधं बलवत्तमां यया सपत्नीं बाधते यजा संविन्दते पतिम् उत्तानपर्णे सुभगे सहमाने सहस्पति सपत्नीं मे पराधमपतिं मे केवलं कृधि उत्तराहमुत्तर उत्तरेदुत्तराभ्यः अथा सपत्नी या ममाधरा साधराभ्यः न ह्यस्यै नाम गृह्णामिनो अस्मिन् रमते जने परामेव परापतकं सपत्नीं नाशयामसि अहमस्मि सहमानाथत्वमसि सासहिः उभे सहस्पति भूत्वा सपत्नीं मे सहावहै उपते धाकुं सहमानामभित्त्वा धाकुं सहीयसा मामनुप्रते मनोवत्सङ्गौरिवधावतु पथावारिवधावतु उदसौ सूर्यो अगादुदयं वामको भगः अहं तद्विद्बलापतिमभ्यसाक्षिविशासहिः अहं केतुरहं मूर्धाहमुग्राभिवाचनी ममेदनुक्रतुं पतिः सेहानाया उवाचरेतु मम पुत्राश्शत्रुहणोऽथो मे दुहिता विराट् उताहमस्मि सञ्जया पत्युर्मे श्लोक उत्तमः येनेन्द्रो हविषाकृत्य भवन् दिव्युत्तमः अहं तदकृते वा असपत्ना किलाभवम् असपत्ना सपत्निघ्नी जयञ्चभिभूवरीः आवित्सि सर्वा सागुं राधोपर्चो अस्थेयसामिव समजैषमिव अहगुं सपत्नीरभिभूवरीः यथाहमस्य वीरस्य विराजाभिधनस्य च अक्षीभ्यान्ते नासिकाभ्यां कर्णाभ्यां चुबुकादधि यक्ष्मकं शीर्षण्यं मस्तिष्काज्जिह्पाया विवृहामि ते ग्रीवाभ्यस्त उष्णिहाभ्यः केकसाभ्यो नूक्यात् यक्ष्मन्दोषण्यमगुंसाभ्यां बाहुभ्यां विवृहामि ते आन्त्रेभ्यस्ते गुदाभ्योपनिष्ठोर्हृदयादधि यक्ष्मं मतस्नाभ्यां यक्नः प्लाशिभ्यो विवृहामि ते ऊरुभ्यान्तेष्ठीवद्भ्यां जङ्घाभ्यां प्रपदाभ्यां यक्ष्मगुश्रोणीभ्यां भासदाद्भगुंससो विवृहामि ते अङ्गादङ्गाल्लोम्नो लोम्नो जातं पर्वणि पर्वणि यक्ष्मगुं सर्वस्मादात्मनस्तमिमं विवृहामि ते मेहनाद्वलङ्करणाल्लोमभ्यस्ते नकेभ्यः यक्ष्मगुं सर्वस्मादात्मनस्तमिमं विवृहामि ते परादेहिशाबल्यं ब्रह्मभ्यो विभजावसु कृत्यैषा पद्वती भूत्वा जाया विशते पतिम् अश्लीलातनुर्भवति रुशती पापयामुया पतिर्यद्वद्भै वाससास्वमङ्गमभिधित्सति क्रूरमेतत्कटुकमेतदपाष्ठवद्विषवन्नैतदत्तवे सूर्याय यः प्रत्यक्षं विद्यात् स एतत्प्रतिगृह्णीयात् आशसनं विशसनमथो अधिविचर्तनम् सूर्यायाः पश्य रूपाणि तानि ब्रह्मोतसगुंसति उष्णेन वायवुदकेने यदि तिः केशादुपपतु आप उन्दन्तु जीवसे दीर्घायुत्पाय वर्चसे ज्योक्च सूर्यं दृशे येनावपत्सपिताक्षुरेण सोमस्य राज्ञो वरुणस्य विद्वान् तेन ब्रह्माणोपपतेदमस्यायुष्माञ्जरदष्टिर्यथा यथा सदयमसौ येन पूषा बृहस्पतेरग्नेरिन्द्रस्य चायुषेव पतु तेनास्यायुषेव पसौ श्लोक्यायस्पस्तये येन भूयश्चरात्ययञ्ज्योक्च पश्याति सूर्यं तेनास्यायुषेव पसौ श्लोक्यायस्पस्तये येन पूषा बृहस्पतेरग्नेरिन्द्रस्य चायुषेव पतु तेन ते वपां यसा वायुषा वर्चसा यथा ज्योक्सुमना असा आह यत्क्षुरेण मर्चयता सुपेशसा वप्त्रावपसि केशानु शुन्धिशिरो मास्यायुः प्रमोषीः उप्पाय केशानु वरुणस्य राज्ञो बृहस्पतिः सविता सोमो अग्निः तेभ्यो निधानं बहुधान्वविन्दन्नन्तराद्या वा पृथिवी अपस्सुवः आयुर्दादेव चरसङ्गृणानो घृतप्रतीको घृतपृष्ठो अग्ने घृतं पिबन्नमृतं चारुगव्यं पितेव पुत्रं जरसेन एवम् आतिष्ठे ममश्मानमस्मे वत्पङ्कुस्थिरो भव अभितिष्ठभृतन्यतः सहस्तभृतनायतः रेवतीस्त्वाव्यक्ष्णन् कृत्तिकाश्चाकृन्तङ्गुस्त्वा धियो वयन्नवग्ना अवृञ्जन् सहस्रमन्तागुम् अभितो अयच्छन्
Debir Debaja Paritisa Vitre Mahatada Sama Bhavan Mahitpanam Ya Akruntandava Yaduja Atan Batajascha Debir Anta Nabhito Dadanta Tastva Debir Jarase Samyajanpa Yushmanidam Parithatspa Pasaha Parithatta Dhatta Pasa Sainagum Shataju Shankrunuta Deer Ghamajuhu Bruhaspati Prayachadvasa Etat Soma Jaragne Parithatabau Jaranga Chasi Parithats Papaso Baba Krishti Nama Pishasti Papa Shatanja Jeeva Sharada Suvarcha Rajas Chapo Shabupasam Yajaspa Paridam Vaso Adhithas Pastaje Bhurapi Nama Pishasti Papa Shatanja Jeeva Sharada Puruchir Vasuni Charyo Vibhajasi Jeevandu Iyanduruktat Paribadhamana Sharma Parutham Punatina Agatu Pranapanam Pyam Paramamharanti Priyadepanakum Subhagamekhalejam Rutasya Goptri Tapasah Paraspik Nati Rakshasahamana Aratihi Sanasabantamanuparihi Bhadraya Bhartaraste Mekhale Parishama Mitrasya Chakshadharunambari Yaste Jojashaspisthavirakum Samiddham Anahanasyam Vasananjarishnu Paritam Vajya Jirandatheham Rame Vishnu Ichakra Maji Trajidane Dadajiva Adam Samo Na Mahasya Maha Ova Ye Sri So Mangra Janam Varuna Atniman Varabhamahe Adityam Vishnu Garyam Pavahai Brahmana Ancha Pavahai Ruhavva Pahati Aru Aruan Itaye Sudaruan Jivaprasthani Iyaruan Purpurjayo Ya Hathapa Atham Pujya Mangira Asoya Ayo Arohan Arohan Danaya samadhi mahi ayidi swahi mahi vrushan jyava ahotra yapova avova sahi po Aji Raya Jini Mahitva Bodhana Yasamadhi Mahi Aji Raya Swahim
Mahe Varshan Dhyapa Utra Dhyapa Vata Aiva Aye Sanveva Ide Mano Vata Brahme Divirdata Pari Vishwa Nitapya Naya Vichakra Vaiva Uvato Uvato Yeda Pratyakne Hoi Arasara Ye Truna Hima Swata Hari Om Thank you.
Namaste Agnavojase Grunandi Deva Krishtayaha Amaira Mitra Martaya Dotambo Visvaveda Samhavyava Hamamartyam Jishtam Runjase Gira Upatva Jama Yogi Rode Dasidira Havishkrutaha Vajurani Ke Aspiran Upatva Agne Divedi Vedosha Vastrapdhiya Vajum Namo Bharamta Yemasi Jaravoda Sati Vitti Visevi Se Jikniyaya Tomang Grudra Yatru Sikam Pradityam Charamat Varango Pita Yapraho Yase Marutviragna Agahi Asvannatva Varavantam Vandatya Agdin Namo Vihi Samrajantam Atvaranam Aurva Bhugavasuchi Mopnavana Vadahuve Agnim Samudravasitam Agnimindhano Manasadhyantadetamartyaha Agnimindevivasvavihi Adipratnasvareda Sojyotipasam Divasaram Paro Oyadityade Devi Agnim Vavratam Tamatvaranam Urutamam Achanapte Sahasvate Agnistikmena Sochi Sayang Sadvishvanya Hartrinam Agnirno Vangsate Rajim Agnem Roda Mahangasya Yadeva Injanam Yetha Varihi Rasatam Agne Rakshano Angasa Pradeshmadevari Shataha Tavishte Rajarodaha Agne Ingsva Yedava Swaso Deva Sadavaha Aram Vahantyasavaha Nitvanakrivispade Yamantam Dimahe Vajam Suvira Magna Ahuta Agnir Murtha Divakaka Pratiprothivya Ayam Abam Redam Sujinvati Om Saptate Akne Samita Sapta Dikpa Sapta Dalaya Sapta Dama Priyani Sapta Hotra Sapta Dhatta Yanti Sapta Yodhi Raprasma Gurte Naspaha Purnavdi Vattaman Yogi Sarvam Vaivo Urnavdi Sarvam Eva Apnodi Ato Iyam Vaivo Urnavdi Asyam Eva Pratidishtadi Narayanaya Vitmahe Vasudevaya Dhimahi Tanna Vishnu Prajodayad Mahadevyecha Vitmahe Vishnu Patnecha Dhimahi Tanna Lakshmi Prajodayad Thank you.
బలాలు నీకు నతనికి తగును.
Thank you.